नवसंवत्सरः अस्मान् स्मारयति प्रत्यहं परिवर्तनं नित्यं प्रगतिरेव लक्ष्यं च इति। नवप्रभातं जीवनस्य नूतनाध्यायस्य उद्घाटनसमं न्यूनम्, यतः एतेन जागर्ति अन्तर्निहिता शक्तिः समेषाम्। एष कालः आत्मविश्वासस्य साधनायाः आन्तरिकबलस्य च संवर्धनपरः विशेषावसरः। अयि संस्कृताः दर्शकाः, भवदीया वार्तावली संस्कृतदृष्टेः परिष्कारस्य प्रयासस्वरूपा। यत्र घटनाः संस्कृतं सूचनारूपेण एव न प्रत्युत चिन्तनस्य प्रेरणास्रोतस्त्वेन भवन्ति प्रस्तुताः। अहं लता वशिष्ठः नारायणदत्त सहकृता अस्मि पुनरपि उपस्थिता। सस्वागतं नमः सर्वेभ्यः संस्कृतप्रियेभ्यः। प्रारभामहे अद्यतनीं वार्तावलीं विचार विशिष्टया सुभाषितावल्या सह। विप्रो वृक्षस्तस्य मूलं च सन्ध्या वेदा शाखा धर्मकर्माणि पत्रम् तस्मान्मूलं यत्नतो रक्षणीयम् छिन्ने मूले नैव शाखा न पत्रम्। ज्ञानी व्यक्ति एक वृक्ष के समान होता है। उस ज्ञान रूपी वृक्ष की जड़ नित्य उपासना है, वेद उसकी शाखाएं हैं और अच्छे कर्म उसके पत्ते हैं। इसलिए उस जड़ की विशेष देखभाल करनी चाहिए, क्योंकि जड़ नष्ट हो जाने पर न शाखाएं बचती हैं और न पत्ते। A wise person is like a tree. The root of that tree of knowledge is daily worship. The Vedas are its branches and good deeds are its leaves. Therefore, the root must be carefully protected, because if the root is destroyed, neither the branches nor the leaves will survive. साधु मूलं सर्वदैव रक्षणीयम् इति सर्वैः सन्धारणीयमेव। एतदेव तथ्यं संस्मरन्तः वार्तावलीम् अन्वर्थयन्तः च प्रस्तुमः साम्प्रतं प्रवाहि वार्ताः। प्रधानमंत्री नरेंद्र मोदी नोएडा स्थितस्य अन्ताराष्ट्रिय विमानपत्तनस्य प्रथमचरणम् उद्घाटितवान्। भारतं वैश्विक विमाननकेन्द्रं भवेत् इति एतद्दिशि महत्त्वपूर्णः पदक्रमः एषः उत्तरप्रदेशस्य अर्थव्यवस्थायां परिवर्तनपरं प्रभावम् आपादयिष्यति। पश्चिमैष्या क्षेत्रे प्रवर्तमाने संघर्षमध्ये प्रधानमन्त्रिणः नरेंद्र मोदिनः उपराज्यपालैः मुख्यमन्त्रिभिः च समं महत्त्वपूर्णम् उपवेशनं समाचरितम्, यत्र ऊर्जसुरक्षा नागरिकाणां च हितं निध्याय सुरक्षां सुनिश्चेतुं बलं प्रदत्तं गतम्। ऐषमः प्रतिष्ठिते रामनाथ गोयनका एक्सीलेंस इन जर्नलिज्म अवार्ड्स इत्येतस्मिन् समारोहे मुख्यातिथित्वेन उपस्थितः उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः विजेतृभ्यः सम्माननं प्रदत्तवान्। अत्रान्तरे पत्रकारिता क्षेत्रेण सम्बद्धाः 18 श्रेणीगताः 25 पुरस्काराः प्रदत्तं गताः। केन्द्रप्रशासनेन राज्येभ्यः वाणिज्यिकस्य एलपीजी इत्येतस्य वातीन्धनस्य प्रतिशतं 20 वृद्धिः कृता, येन साम्प्रतं देशे तैलभाण्डारः समेध्य 70% मितात्मकः सञ्जातः। केन्द्रीय मंत्रिमण्डलस्य समुपवेशने वायवीयं सम्पर्कं वर्धयितुं संशोधितोड्डयन योजनायै स्वीकृतिः प्रदत्तं गता। अत्रान्तरे आव्रजनस्य प्रवेशानुमतिपत्रस्य विदेशी पञ्जीकरणस्य तथ्यानां च विशेषावलोकनपराणां योजनानां पुनः प्रवर्तयितुमपि स्वीकृतिः प्रकाशितं गता। नवदिल्ली स्थिते स्वामिनारायणाक्षरधाम मन्दिरे श्री नीलकण्ठवर्णि महाराजवर्यस्य 8,100 फीट परिमितायाः विशाल प्रतिमायाः प्रतिष्ठापनं समाचरितं गतम्। विश्वस्य सर्वाधिकोत्तुंग मूर्ति प्रतिष्ठा महोत्सवः ब्रह्मस्वरूपस्य महन्त स्वामी महाराजवर्यस्य मार्गदर्शने भक्तिभावनया च सम्पन्नताङ्गतः। ईरान संयुक्त राज्य अमेरिका संघर्षमालक्ष्य मार्को रूबियो इत्येतेन कथितं यत् कतिपयेषु सप्ताहेषु संयुक्त राज्य अमेरिका देशीयं सैन्याभियानं समाप्तं भविष्यति। तत्रैव ईरान देशेन सऊदी अरब देशस्थं स्थात्रम् आलक्ष्य कृते आक्रमणे संयुक्त राज्य अमेरिका देशस्य 12 सैनिकाः व्रणिताः जाताः। प्रवाहि वार्तासु समाजस्य, देशस्य, संस्कृतेः च विविधाः पक्षाः प्रतिबिम्बिताः जाताः। एतासां वार्तानां माध्यमेन वयं न केवलं घटनाः ज्ञातुं शक्नुमः, प्रत्युत तासां प्रभावमपि अनुभवामः एव।
प्रभावः तु नाट्यपरम्परायाः अपि अनुभूयते अधिकाधिकः इत्यपि तथ्यम्। तर्हि एतदेव तथ्यं दृढीकुर्मः अस्मदीयेन रूपकमहोत्सवाधृतेन एतेन वृत्तविशेषेण। भारतीय ज्ञान विज्ञान बोधन परंपरायां साहित्यस्य अनुपमा अद्भुता च या विधा प्रसिद्धा सा विद्यते रूपक परंपरा। भारतीय ज्ञान परंपरायां रूपकं सा कला यां भारतीय मनीषिणः आत्मज्ञानस्य, इतिहासस्य, धर्मशास्त्रस्य, सामाजिक संरचनायाः, नीतिशास्त्रस्य, सैन्यकौशलस्य, वीरतायाः, सामाजिक विसङ्गतिषु च सव्यङ्ग्यं समाजसुधारस्य राजपद्धतित्वेन अङ्गीकृतवन्तः। रूपकं ज्ञानप्रसारमनोरञ्जनयोः न केवलं साधनम् अपितु पञ्चमवेदस्य सङ्कल्पनया साक्षात् सम्बद्धमस्ति। शास्त्रेषु रूपकस्य अनेके प्रकाराः परिगणिताः, येषु लोके नाटकं विशेषतया प्रसिद्धम्। रूपकं समाजस्य, समाजश्च रूपकस्य अनुकृतित्वेन बुधैः बुध्यते। अस्य अनुकरणस्वभावादेव लोके रूपकाणां मञ्चनम्, अभिनयश्च व्यापकतया प्रचलिते स्तः। भारतीयज्ञानपरम्परायाः अद्वितीयाम् अभिनयपरम्परामुद्दिश्य सद्य एव चतुर्थः अखिलभारतीयः रूपकमहोत्सवः भव्यतया आयोजितः। अस्य आयोजनं केन्द्रीयसंस्कृतविश्वविद्यालयस्य नवदेहलीस्थितस्य संयुक्ततत्त्वावधानेन पुणे स्थितस्य डेक्कन् कालेज् इत्येतस्य IKS-EDS इति केन्द्रेण विहितम्। अस्मिन् महोत्सवे सम्पूर्णभारतदेशात् 14 नाट्यदलानां सहभागिता अभवत्। नाट्यशास्त्रस्य प्रायः सर्वेषां नियमानाम् अनुगमनं प्रकृत्य महोत्सवस्य शुभारम्भः पूर्वरङ्गेण रङ्गदैवतपूजनेन च सम्पन्नः। अथ प्रत्येकनाटकस्य समापनं च भरतवाक्येन अभवत्। मार्च मासस्य 29 दिनाङ्कपर्यन्तं प्रवृत्ते अस्मिन् महोत्सवे अर्जुनोर्वशीयं श्रमफलं प्रबोधनं, स्थावराः आपः, आनन्दभारतं, माणवकगौरवं, नर्तनशाला, मेनका विश्वामित्रं, भीष्मायणं, पूर्वशाकुन्तलं, भीष्मप्रतिज्ञा, नलदमयन्तीयं, वीराङ्गना हीरादि, भारतज्ञानपरम्परा इति 14 नाटकानि विभिन्नरसैः स्निग्धानि प्रस्तुतानि। एवं रूपकपरम्परा भारतीयज्ञानविज्ञानस्य निधिः अस्ति, या कलां, शिक्षां, समाजं च दृढयति। रूपकमहोत्सवसदृशकार्यक्रमाः अस्याः परम्परायाः संरक्षणं कुर्वन्ति, नवसन्ततिं च तया सह संयोजयन्ति, अथ शास्त्रीयनाट्यनियमानां संवर्धनं कुर्वन्ति, युवकलाकारेभ्यश्च प्रोत्साहनं ददति। जयेत् रूपकं, विजयेच्च रूपकमहोत्सवः। तेजप्रकाशविहितं वार्तावलीवृत्तं DD न्यूज़। महाशय धर्मपाल जी के 130वें जन्मदिन पर MDH मसालों पर पाइए 10% एक्स्ट्रा। अब स्वाद के साथ बचत भी। अब पाइए बचत ही बचत। टर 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 सिस्टर बीना का मैसेज आया है, अर्जेंट। लिखा है, मेरे बच्चे के ट्रीटमेंट के लिए 1 लाख रुपए चाहिए डॉक्टर, तुरंत भेज दीजिए प्लीज। सिस्टर बीना, मैं पहले सिस्टर बीना को फोन करके पूछूंगी, फिर भेजूंगी, क्योंकि मैं मूर्ख नहीं हूँ। वेल डन डॉक्टर। UPI कहता है अगर पहचान के व्यक्ति से भी ऐसे मैसेज आए तो हो सकता है कि उनके मैसेजिंग ऐप हैक्ड हो। तो पहले नॉर्मल कॉल करके चेक करो और कहो मैं मूर्ख नहीं हूँ। जाइए आप भी किसी का टेस्ट लीजिए। जरा सी हंसी दुलार जरा सा, जरा सी अनबन प्यार जरा सा, यही तो अमूल
3 महीने में पैसे डबल? वाह, फास्ट और हाई रिटर्न्स भी। क्या स्कीम है? कल तो नहीं थी यहाँ। और कल होगा भी नहीं। तूने कभी 5 ओवर में डबल सेंचुरी मारी है? ऐसे स्कीम के बहकावे में आके हम धोखा खा सकते हैं। और आरबीआई कहता है अपना पैसा सुरक्षित रखो और समझदारी से निवेश करो। अगर ज्यादा रिटर्न के पीछे भागोगे तो रिस्क भी उतना ही उठाओगे। और फास्ट रिटर्न से बच के। और फास्ट बॉलिंग से भी। आरबीआई कहता है जानकार बनिए, सतर्क रहिए। सिप सिप जीरा सिप जीरा सिप, एमडीएच का जलजीरा जीरा सिप, जीरा सिप जीरा सिप, प्यास बुझाए ठंडक लाए सबको भाए जीरा सिप, एमडीएच का जलजीरा जीरा सिप। जीरा सिप, असली रिफ्रेशिंग, असली स्वाद, असली मजा। साधु अधुना अस्ति समयः विशेष संवादस्य प्रस्तुतेः। अद्य च संवादक्रमे शिक्षण क्षेत्र सम्बद्धः जनः अस्ति अस्माभिः आहूतः। अद्य तावत् पश्यामः संस्कृत शिक्षक विशेषेण सह साधितं भाषापेक्षं विशेष संवादम् एतम्। नमो नमः वार्तावली दर्शकाः। वार्तावल्याः त्रिज्या प्रभागान्तरवर्तिनी संवादक्रमे एतस्मिन् अङ्के अस्माभिः सह संवादार्थम् उपस्थितः अस्ति कश्चन विशिष्टः संस्कृतशिक्षकः, यः सहस्रशः छात्रान् अथ च सामाजिकान् संस्कृतसम्भाषणं पाठितवान्। संस्कृतशिक्षकः सन् कुशलसङ्घटकः असौ अस्ति श्रीमान् कौशलकिशोर तिवारीवर्यः। महोदय, एतस्मिन् संवादक्रमे भवते हार्दिकं स्वागतं व्याहरामि। नमो नमः। नमो नमः। महोदय, सर्वप्रथमं वयं ज्ञातुमिच्छामः भवतः जीवनयात्रायाः विषये। भवान् कदा कुत्र संस्कृतम् अधीतवान्? वस्तुतः मम जीवनयात्रा काचित् विशिष्टा यात्रा नास्ति। यथा सामान्याः छात्राः संस्कृतक्षेत्रं प्रति आगच्छन्ति तथैव अहमपि आगतः। मम जन्म बिहारप्रदेशस्य पूर्वीचम्पारण्यम् इति जनपदस्य एकस्मिन् लघुग्रामे जातः। मम पिता कृषकः अस्ति। अत्यन्तं संस्कारी वैष्णवपरिवारः। मम मातृपक्षीयाः संस्कृतक्षेत्रे आसन्, नाम मातुलादयः। तत्र विशेष्य कामेश्वर सिंह दरभंगा संस्कृतविश्वविद्यालये ज्योतिष्प्राध्यापकरूपेण मम मातुलः डॉक्टर दिनेश ओझा, तस्य प्रेरणया एव अहं संस्कृतक्षेत्रम् आगतः। मम विद्यालयशिक्षा तत्रैव बिहारे एव जाता। अनन्तरं काशीम् आगत्य सर्वविद्याध्ययनादिकं कृतं। तत्रैव प्रायशः 2000तमे वर्षे संस्कृतभारत्या सह मम परिचयः जातः। तदा अहं शास्त्रीकक्षायां पठन् आसम्। तत्रैव संस्कृतकार्यं कुर्वन् अग्रे अग्रे यथा यथा संघटनेन उत्तरदायित्वं दत्तं, कार्यं कृतं। भाषा विशेषज्ञत्वेन भवान् विविधासु संस्थासु गच्छति, तत्र NCERT भवतु SCERT वा, तत्र भवदीयः वस्तुतः कः अस्ति अनुभवः? वस्तुतः न केवलं तादृश शैक्षणिकसंस्थानेषु अपि तु समाजे अपि इदानीं पश्यामः तर्हि न केवलं संस्कृतभाषादृष्ट्या अपि तु भारतदृष्ट्या, भारतीयतादृष्ट्या, भारतीयगौरवदृष्ट्या समग्र समाजे एकम् उत्तमं सुन्दरं वातावरणं दृश्यते। तथैव शैक्षणिकसमाजे अपि विशेषेण तादृशसंस्थानेषु तत्रत्य जनाः पुनश्च तत्र ये विद्वांसः गच्छन्ति तेषु परस्परम् इदानीं कथं नूतनतया भारतदृष्ट्या, भारतीय ज्ञानपरंपरा दृष्ट्या कर्तुं शक्यते इति वारं वारं जिज्ञासा, तेषां प्रयत्नः इदानीं प्रचलति। वस्तुतः भारताय, भारतीय ज्ञानपरंपरायाः कृते अयम् अवसरः अत्यन्तं सुखदः अस्ति इति अहं भावयामि। तेषु संस्कृतशिक्षणसंस्थानेषु अथवा शिक्षासंस्थानेषु वस्तुतः संस्कृतस्य कीदृशीं स्थितिं भवान् पश्यति अधुना? वस्तुतः अहं पूर्वमपि गच्छामि स्म एतादृश शैक्षिकसंस्थासु। तत्र संस्कृतज्ञानां स्थितिः इत्युक्ते संस्कृतविभागेषु तेषाम् आह्वानं, तत्रैव तेषां कार्यम्। इदानीं विज्ञान, सामाजिकविज्ञान, अर्थशास्त्र, पॉलिटिकल साइंस इत्यादि सर्वविभागेषु संस्कृतज्ञानां गमनागमनं पुनश्च संस्कृतज्ञानां तत्र कार्यं।
किमर्थम् इत्युक्ते राष्ट्रियशिक्षानीतौ एतदुक्तमस्ति यद् भारतीयज्ञानपरम्पराम् आश्रित्य सर्वविधसाहित्यानां रचना भवतु। तर्हि भारतीयज्ञानपरम्परा कुतः आगच्छति? भारतीयज्ञानपरम्परा तु वेद, उपनिषद, पुराण, स्मृतिग्रन्थाः तेभ्यः एव सर्वं प्राप्यते। अतः तन्निमित्तं संस्कृतज्ञाः सर्वत्र अपेक्षन्ते। एतस्मिन्नेव क्रमे तावत् ज्ञातुम् इच्छामि यत् राष्ट्रियशिक्षानीतौ संस्कृतस्य अथ च भारतीयभाषाणां विशिष्य संरक्षणं कथं क्रियमाणमस्ति, पुनश्च एतावता यत् कृतं तत्तु सम्यक् एव, तस्य परिणामः अपि अधुना दृश्यमानः अस्ति। भविष्ये वस्तुतः किं किम् अस्माभिः साधनीयं? कुत्रापि परिवर्तनम् आनेतुं विशेषेण शिक्षणक्षेत्रे तत्र नीतिः, शिक्षकाः, पाठ्यक्रमः, समाजः, अभिभावकः, छात्रः एवं बहुविध आयामाः भवन्ति। अतः सर्व आयामेषु इदानीं जागरूकतायाः आवश्यकता अस्ति। संस्कृतक्षेत्रे अथवा संस्कृतशास्त्रस्य या महिमा अस्ति, यद् तस्य अभिज्ञानमस्ति, तद् वस्तुतः बोधयितुम् अस्माकं संस्कृत कार्यकर्तॄणाम् उपरि अथवा संस्कृतविदुषाम् उपरि महत् उत्तरदायित्वम् आगतमस्ति। वस्तुतः राष्ट्रियशिक्षानीतिदृष्ट्या इदानीं यानि साहित्यानि रच्यमानानि सन्ति, विशेषेण संस्कृतसाहित्यानि, तानि यदि वयं पश्यामः, तानि सर्वाणि अपि साहित्यानि सम्प्रेषणमाध्यमेन अर्थात् संवादमाध्यमेन कथं छात्राः पाठनीयाः, कथं संस्कृतमाध्यमेन संस्कृतं पाठनीयम् इति अत्यन्तं वैज्ञानिकतया सर्वमपि बोधितमस्ति। गतवर्षे केवलं षष्ठकक्षायाः पुस्तकानि आगतानि आसन्। एतस्मिन् वर्षे नवमकक्षापर्यन्तं पुस्तकानि आगच्छन्ति। संस्कृतसाहित्यम् आगतं, किन्तु तेषां पाठनं कथं करणीयं सरलमानकसंस्कृतमाध्यमेन, तया दृष्ट्या अस्माकं संस्कृतभारती कार्यकर्तॄणाम् उपरि महत् उत्तरदायित्वम् आगतमस्ति। वस्तुतः संस्कृतमाध्यमेन कथं पाठनीयं, संस्कृतभारती पद्धति स्वयं सिद्धपद्धतिः अस्ति। तद्वारा लक्षशः छात्राः, न केवलं छात्राः अपि तु सामाजिकाः संस्कृतं पठित्वा धाराप्रवाहरूपेण संस्कृतं वदन्तः सन्ति, संस्कृतशास्त्रं च पठन्तः सन्ति। अतः वयं समग्रदेशे अनन्तरं निश्चयेन एतादृश प्रशिक्षणं शिक्षकेभ्यः दद्मश्चेत् उत्तमं भवेत्। जानीमः वयं यद् भवान् प्रायः 25 वर्षेभ्यः संस्कृतभारत्याः कार्यकर्ता अस्ति, विभिन्नानि दायित्वानि भवान् निरूढवान्। वस्तुतः सङ्घटनबलेन संस्कृतकार्यस्य कीदृशं स्वरूपं भवान् पूर्वं दृष्टवान्, कथं च अधुना पश्यति? बहु उत्तमं पृष्टं। यदा 25 वर्षेभ्यः प्राक् अहं संस्कृतभारत्या सह युक्तः अभवम्, तदा अहं सामान्यतः शास्त्रिकक्षायां पठन् आसम्। किन्तु काशीसदृश शास्त्रनगरी अस्ति सा काशी। तादृशनगर्यां समाजे किं संस्कृतजगति अपि संस्कृतभारत्याः तावती स्वीकार्यता न आसीत्। यतोहि संस्कृतभारती सङ्घटनस्य यद् उदात्तलक्ष्यमस्ति, आरम्भे सम्भाषणं, सम्भाषणात् शास्त्रं प्रति गमनं, पुनश्च शास्त्रद्वारा भारतस्य परमवैभवप्राप्तिः, न केवलं भारतस्य परमवैभवप्राप्तिः अपि तु सम्पूर्णमानवस्य, मानवसमूहस्य अथवा सम्पूर्णसृष्टेः कल्याणं, यथा संस्कृतस्य लक्ष्यं तथैव संस्कृतभारत्याः अपि लक्ष्यं। तदारभ्य वयं शनैः शनैः सर्वमपि अपमानादिकं सोढ्वा कार्यं कुर्वन्तः। इदानीं यदा विद्वद्भिः अवलोकितं संस्कृतभारत्याः लक्ष्यं, तदा इदानीं ते विद्वांसः सहैव संस्कृतसमाजः संस्कृतभारतीं प्रति अत्यन्तं सकारात्मकं भावं दर्शयति। वस्तुतः इदानीं संस्कृतभारती स्वरूपं पश्यामः। भारतस्य सर्वराज्येषु प्रायशः सर्वजनपदेषु 80% विकासखण्डेषु संस्कृतभारती कार्यमस्ति। अहं तु एवं चिन्तयामि, संस्कृतभारती किमपि विशिष्टं सङ्घटनं नास्ति। वस्तुतः संस्कृतप्रेमिणां, संस्कृतानुरागिणां,
सर्वसंस्कृतसंस्थानां सम्भूय कार्यकरणस्य एकं केन्द्रमस्ति। तस्य केन्द्रम् इदानीं देहल्यां सौभाग्येन प्रणवः इति नाम्ना अत्र अन्ताराष्ट्रीयकार्यालयस्य अत्र उद्घाटनं जायमानमस्ति। वस्तुतः तत् केन्द्रम् अद्भुतं केन्द्रं भविष्यति, यत्र अहर्निशं वयं संस्कृतपठनपाठनं संस्कृतकार्यं कर्तुं शक्नुमः। एवं अन्ते तावत् ये अस्माकं दर्शकाः ये संस्कृतप्रेमिणः सन्ति, सम्भवतः संस्कृतभारत्याः कारणेन संस्कृतेन भाषमाणाः अपि स्युः, तादृशेभ्यः दर्शकेभ्यः भवदीयः कः स्यात् सन्देशः? संस्कृतं प्रति यावत् शक्यं सकारात्मकं वातावरणं निर्मातव्यं। संस्कृतस्य वस्तुतः इदानीम् उदयकालः अस्ति। संस्कृतं पठितुं सामान्यः समाजः इच्छति। अस्माभिः संस्कृतकार्यकर्तृभिः तादृशपन्थाह्वानं स्वीकर्तुं सिद्धैर्भाव्यम्। अस्तु महोदय, एतस्मै संस्कृतमयसंवादार्थं भवान् अस्मभ्यं समयं कल्पितवान्। तदर्थं दूरदर्शनसमाचारपक्षतः वार्तावलीगणपक्षतः च भवते हार्दिकान् धन्यवादान् व्याहरामि। नमो नमः। वस्तुतः मादृशाय अत्यन्तं सामान्यसंस्कृतशिक्षकाय भवन्तः अपि अवसरं दत्तवन्तः। तदर्थं भवद्भ्यः सर्वेभ्यः अपि धन्यवादं विरमामि। नमो नमः। महाशय धर्मपाल जी के 130वें जन्मदिन पर MDH मसालों पर पाइए 10% एक्स्ट्रा। अब स्वाद के साथ बचत भी। अब पाइए बचत ही बचत। टर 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 सिस्टर बीना का मैसेज आया है, अर्जेंट। लिखा है, मेरे बच्चे के ट्रीटमेंट के लिए 1 लाख रुपए चाहिए डॉक्टर, तुरंत भेज दीजिए प्लीज। सिस्टर बीना, मैं पहले सिस्टर बीना को फोन करके पूछूंगी, फिर भेजूंगी, क्योंकि मैं मूर्ख नहीं हूँ। वेल डन डॉक्टर। यूपीआई कहता है अगर पहचान के व्यक्ति से भी ऐसे मैसेज आए तो हो सकता है कि उनके मैसेजिंग ऐप हैक्ड हो। तो पहले नॉर्मल कॉल करके चेक करो और कहो मैं मूर्ख नहीं हूं। जाइए आप भी किसी का टेस्ट लीजिए। जब धरती चीर कर निकलता है लोहे का पत्थर और मिलता है मोंगिया के जोश से, फिर तपता है, पिघलता है और बनता है फौलाद। अब होता है सरिया सारी खूबियों के साथ। मोंगिया स्टील, मजबूत देश का मजबूत सरिया। जरा सी हंसी दुलार जरा सा, जरा सी अनबन प्यार जरा सा, यही तो अमूल है स्वाद इंडिया का, यही तो अमूल है टेस्ट ऑफ इंडिया। छोले बने तो गोल्डी छोले मसाले, जहाँ जाएं रिश्ते बनाएं। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी जो रखे मसालों को हर समय फ्रेश। सम्यक् संस्कृतं सर्वत्र संस्कृतं स्यात् इत्येव अस्मदीया कामना। तावत् अधुना समयः अग्रिमप्रभागस्य प्रस्तुतेः। आम्, संस्कृत संगीत निर्झरी प्रभागे पंचवर्षीयायाः कन्यायाः राधिका कर्माकर इत्येतस्याः सुमधुर स्वरेण प्रस्तुतं स्तोत्रमिदं शृणुमः। सर्वमङ्गलं माङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। सर्वमङ्गलं माङ्गल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते। ऐ गिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरवृन्द शिरोधिनि वासिनि विष्णुविलासिनि जिष्णुते। भगवति हे सिद्धिगन्ध कुटुम्बिनि भूरि कुटुम्बिनि भूरि कोटे। जय जय
सुमधुरमेतत्। दर्शकाः जानन्त्येव भवन्तः यत् भवतां प्रतिक्रियामात्रेण भवामः वयम् अनुप्राणिताः इति। सत्यं तावत् वार्तावल्याः अद्यतनः अङ्कः अवसानमेति अधुना। पुनरायास्यामः अग्रिमे सप्ताहे नवविषयैः, नवदृष्ट्या, नवचेतनया च सह। सम्प्रति सर्वं शुभम् अभिलक्ष्य सर्वान् नमस्कुर्मः। आपत्सुमग्नः स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैतच्छठत्वं मम भावयेथा क्षुधार्तृषार्ता जननीं स्मरन्ति। जगदम्ब विचित्रमत्र किम् परिपूर्णा करुणास्ति चेन्मयि। अपराध परम्परा परम् नहि माता समुपेक्षते सुतम्।